श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने नमश्री शंकरानंद गुरुपादांबु जन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे। अत्र अद्य श्लोक संख्या 38। अस्य श्लोकस्य अर्थः पूर्वस्मिन् दिने उक्तः। निर्जगद्व्योमदृष्टं चेत् प्रकाशतमसी विना क्वदृष्टं किञ्च ते पक्षे न प्रत्यक्षं वियत् खलु इति वर्तते। तत्र तार्किकाणाम् अयम् आक्षेपः आसीत्, सृष्टेः पूर्वम् इतरेषां चतुर्णां भूतानाम् अभावं स्वीकुर्मः, किन्तु आकाशः नित्यः, अतः सृष्टेः पूर्वमपि तदस्त्येव। कथम् आकाशः नासीत् इत्युच्यते इति आशङ्का कृता। पञ्चभूतानि न सन्ति इति यथा ज्ञातुं शक्यते, तद्वदेव पञ्चभूतानां मध्ये चत्वारि भूतानि सृष्टेः पूर्वं नासन् इति भवता स्वीक्रियते। तर्हि तथैव आकाशस्यापि अभावः स्वीक्रियताम् इति सिद्धान्तिना उक्तम्। इदानीम् अग्रिमः श्लोकः, श्लोकसङ्ख्या 39 भवति। सद्वस्तु एकक्षणम्। सद्वस्तु शुद्धं त्वस्माभिः निश्चितैरनुभूयते, तूष्णीं स्थितौ न शून्यत्वं शून्यबुद्धेश्च वर्जनात् इत्यस्ति। तत्र एवम् अवतरणिका कृता, ननु दर्शनाभावः सद्वस्तुन्यपि समानः इत्याशङ्क्य सतः सर्वानुभवसिद्धत्वात् नैवम् इत्याह सद्वस्तु शुद्धं तस्माभिरिति। तेन एवं शङ्क्यते, सृष्टेः पूर्वम् आकाशः आसीदिति ज्ञातुं यदि न शक्यते, तर्हि सृष्टेः पूर्वं सद्वस्तु आसीदिति कथं वा ज्ञातुं शक्यते। दर्शनाभावः आकाशे तथा सद्वस्तुनि उभयत्र समानः खलु। दर्शनाभावः सद्वस्तुन्यपि समानः, न हि सद्वस्तु दृश्यते सृष्टेः पूर्वम् इत्याशङ्क्य सतः सर्वानुभवसिद्धत्वात् नैवम् इत्याह सद्वस्तु शुद्धं त्वस्माभिः। तत्र उच्यते सद्वस्तु सर्वानुभवसिद्धम्। अस्य कोऽर्थः, अन्यस्य विशेषस्य अभावेपि केवलं सत्ता सर्वैरपि अनुभूयते। सत् अथवा सत्ता, चैतन्यम्, आनन्दः, एतत्त्रयं ब्रह्मणः स्वरूपम्। एवं सति घटः अस्ति न वा इति संशयः स्यात्, घटो नास्ति इति विपर्ययः स्यात्, आत्मनि तु अहम् अस्मि न वा इति संशयः कदापि न जायते। एवमेव अहं नास्मि इति विपर्ययोऽपि न जायते। तथैव या सत्ता वर्तते आत्मनः, सा सत्ता अपि आत्मस्वरूपत्वात् सर्वैः अवश्यम् अनुभूयते। सर्वानुभवसिद्धं तत् सत्। सद्वस्तु शुद्धं तस्माभिः, सृष्टेः पूर्वं तत् सद्वस्तु आसीत्, अर्थात् केवलं सद्वस्तु भवितुमर्हति इति इदानीमपि अस्माभिः अनुभवेन ज्ञातुं शक्यते। यथा तूष्णीं स्थितौ सद्वस्तु शुद्धं तस्माभिः निश्चितैरनुभूयते, तूष्णीं भावे यथा सुषुप्तौ। सुषुप्तौ अन्यस्य सर्वस्य अभावेपि पूर्वमुक्तम् आत्मा तु तदानीमपि आसीदेव। तर्हि आत्मस्वरूपभूता सत्ता तदानीमपि वर्तते। तथा च स्वरूपभूतायां सत्तायां प्रमाणान्तरं नापेक्षितम्।
आत्मनि प्रमाणान्तरं नापेक्षितं तथैव आत्मस्वरूपभूतत्वात् सत्तायामपि प्रमाणं नापेक्षितम् ननु तूष्णीं भावे शून्यमेव इतरस्य कस्यापि प्रतीत्यभावात् इत्याशङ्क्य शून्यस्यापि प्रतीत्यभावात् तूष्णीं स्थितौ न शून्यत्वं शून्यबुद्धेश्च वर्जनात् इत्यस्ति। अस्य अयमर्थः शुद्धं सद्वस्तु अस्माभिः तूष्णीं स्थितौ अनुभूयते तच्च शून्यत्वं न अर्थात् इतरेषां विशेषाणाम् अभावे यदा केवलः आत्मनस्थितिः तस्याम् अवस्थायां शून्यत्वम् इति न वक्तव्यम्। सुषुप्तौ शून्यमासीत् इति यदि कश्चित् वदति तर्हि शून्यम् अस्ति अथवा आसीत् इति केन वा ज्ञातम्? शून्यस्य सिद्धिरेव न भवति यदि कश्चिदन्यः आत्मा नास्ति। अतः शून्यस्य सिद्ध्यर्थं वा कश्चिदन्यः वक्तव्यः तदा तस्य आत्मनः सत्त्वादेव शून्यमिति वक्तुं न शक्यते। यतः शून्यम् आसीत्, सुषुप्तौ शून्यम् आसीत्, सुषुप्तौ शून्यं मया अनुभूतम् इति यदि कश्चिद् वदति तर्हि तस्य शून्यस्य ज्ञातृत्वेन कश्चित् तत्र भवेदेव। यदि तदा कोऽपि नासीत् सर्वं शून्यम् इत्युच्यते तर्हि शून्यस्य अनुभवः केन जातः इति वक्तुं न शक्यते। अतः शून्यबुद्धेरपि वर्जनात् सर्वं शून्यमिति स्वीकारे शून्यबुद्धिरपि नास्ति तथा च शून्यबुद्धेरभावे शून्यमपि न सिद्ध्यति। अग्रे ननु तर्हि सद्बुद्ध्यभावात् सत्त्वमपि न घटते इति शङ्कते सद्बुद्धिरपि चेन्नास्ति मास्त्वस्य स्वप्रभत्वतः निर्मनस्कत्वसाक्षित्वात् सन्मात्रं स्वगमं नृणाम् एवं शङ्कते। सद्बुद्धिः तर्हि तूष्णीं स्थितौ यथा सुषुप्तौ इति मया पूर्वमुक्तं तदा सद्बुद्धिः किं जायते वा? अहं सद्रूपः आत्मा अस्मि अथवा इदानीं केवलं सद्वर्तते इति बुद्धिः जायते वा इति चेत् सद्बुद्धिरपि चेन्नास्ति तदा वदति सिद्धान्ती मास्तु अस्य स्वप्रभत्वतः सतः सिद्ध्यर्थं सद्विषया बुद्धिः भवेदेव इति न नियमः। तादृशबुद्धेरभावेपि सद्वस्तु सिद्ध्यति। कुतः सिद्ध्यति? स्वप्रभत्वतः। स्वप्रभत्वं नाम स्वप्रकाशत्वं। पूर्वमुक्तं सद्रूपः आत्मा स च आत्मा स्वप्रकाशः। आत्मनः स्वप्रकाशत्वादेव तस्य सिद्ध्यर्थं किमन्यदपेक्षितं? यथा घटस्य सिद्ध्यर्थं दीपः अपेक्षितः तथा च स्वव्यतिरिक्तं दीपं विना घटो न प्रकाशते। किन्तु दीपे एवं नास्ति। दीपस्तु स्वव्यतिरिक्तदीपान्तरं विनापि स्वयं प्रकाशते। अतः सद्वस्तु आत्मस्वरूपं तत् आत्मा स्वप्रकाशः तेन सद्बुद्धेरभावेपि तत् सिद्ध्यति। निर्मनस्कत्वसाक्षित्वात् सन्मात्रं सुगमं नृणाम्। तस्य स्वप्रकाशत्वात् न तद्बुद्ध्यभावः अनिष्टः इति परिहरति मास्त्वस्येति। ननु स्वगोचरबुद्ध्यभावे कथं सद्वस्तु अवगन्तुं शक्यते इत्यतः निर्मनस्कत्वसाक्षित्वात्। तदा उच्यते निर्मनस्कत्वसाक्षित्वात्। सद्रूपं कथं भवति? निर्मनस्कत्वं। यथा सुषुप्तौ मनसः लयः। मनः वर्तते चेत् मनोवृत्तिः जायते। मनः न स्यात् केवलः आत्मा स्यात्। अत एव अन्तःकरणोपहितं चैतन्यम् इत्युच्यते साक्षिलक्षणम्। अन्तःकरणं तस्मिन् काले न भवेत् किन्तु कश्चन चेतनः सर्वम् उदासीनः सन् पश्येत्। तादृशी या स्थितिः। मनोवृत्तेरभावः किन्तु केवलः आत्मा वर्तते। अन्तःकरण उपहितं चैतन्यं साक्षी इति निर्मनस्कत्व अर्थात् मनसः अभावकालीन साक्षित्वं केवल आत्मभावः
तेन सन्मात्रं सुगमं नृणाम् इदमेव सन्मात्रम्। तत्र मात्रशब्दः वर्तते, मात्रशब्देन सद्व्यतिरिक्ताः विशेषाः व्यावर्त्यन्ते। एवञ्च मनसः अभावे, मनसः अभावे इत्यस्य अयमर्थः मनसोऽप्यभावे, स्थूलशरीराणां स्थूलविषयाणां वा प्रागेव अभावः, मनसोऽप्यभावे केवलः आत्मा तिष्ठति, स एव साक्षी, तस्य स्वरूपमेव सत्त्वम्। अतः पुनः अत्र सन्मात्रसाधनाय प्रमाणान्तरं नापेक्षितम्। मनोजृम्भणराहित्ये यथा साक्षी निराकुलः मायाजृम्भणतः पूर्वं सत्तथैव निराकुलम्। ननु तर्हि सद्बुद्ध्यभावात् न अग्रे एवं निष्प्रपञ्चस्य साक्षिणः तूष्णीं स्थितौ भानं प्रदर्श्य। एतावता किमुक्तं ग्रन्थकारेण इत्युक्तौ लोकेऽपि सृष्टेः परमपि केवलः आत्मा सद्रूपः आत्मा भवति इत्यत्र तूष्णीं भावः सुषुप्तिः दृष्टान्ततया उक्तः। तस्याम् अवस्थायां केवलः सद्रूपः आत्मा तिष्ठति। कुतः तिष्ठति तथा? यथा तत्र विक्षेप आपादकं मनः नास्ति, एवमेव विक्षेपापादकमनसः अभावे केवलः साक्षी यथा तिष्ठति सन्मात्रतया, तथैव सृष्टेः पूर्वं विक्षेप आपादिकायाः मायायाः अभावात् केवलं सन्मात्रं ब्रह्म तिष्ठति। मायाजृम्भणतः पूर्वम् इति उत्तरार्थम्। तत्र मनोजृम्भणराहित्ये मनसः जृम्भणं नाम मनसः परिणामाः, तेषाम् अभावे यथा केवलः साक्षी तिष्ठति निराकुलः, निराकुलः इत्यस्य विक्षेपरहितः इति यावत्, तथैव मायाजृम्भणतः मायापरिणामानाम् उद्भवात् प्राक् सत्तथैव निराकुलं सदपि सद्रूपं ब्रह्मापि विक्षेपरहितं केवलं तिष्ठति। इतः परं संक्षेपेण मायां निरूपयति। मायायाः किं लक्षणम् इत्यतः निस्तत्वेति। निस्तत्वा कार्यगम्यास्य शक्तिर्मायाग्निशक्तिवत् न हि शक्तिः क्वचित् कैश्चित् बुध्यते कार्यतः पुरा। मायायाः किं लक्षणम् इत्यतः निस्तत्वेति। निस्तत्वा जगत्कारणभूतात् सद्वस्तुनः पृथक् सत्वरहिता। निस्तत्वा नाम सत्वरहिता। सत्वं मायायां नास्ति, सत्वं ब्रह्मणो धर्मः। यद्यपि सत्तायाः अभावेपि माया असद्रूपात् न भवति, तावता सत्वमस्ति इत्यपि न। अत एव अनिर्वचनीया, न सति न वा असति। तस्मात् सत्वराहित्यम् अभिप्रेत्य निस्तत्वा इत्युच्यते। तर्हि सत्वस्य सुतराम् अभावे तस्य व्यवहारविषयत्वम् अपि न स्यात्। कुत्र तिष्ठति तत्? शशविषाणतुल्यमेव स्यात् इति चेत् तथा न। ब्रह्मणि विद्यमाना या सत्ता सा एव सत्ता मायायां भवति, न तु स्वतः। अतः निस्तत्वा इत्युच्यते, स्वतः सत्वराहित्यम्। तर्हि एतादृशी माया वर्तते इत्यत्र किं प्रमाणम्? श्रुतिस्तु वर्तते एव। लोकेऽपि ज्ञातुं शक्नुमः कार्यगम्या। यस्मात् मायायाः कार्यं जायते अस्माभिर्ज्ञायते च, तेन अस्य कार्यस्य कारणीभूता माया इति काचित् शक्तिर्वर्तते। यथा शुक्तौ रजतस्य अध्यासः जायते, शुक्तौ रजतं प्रतीयते इत्युक्तौ तत्र रजतस्य कारणीभूतं शुक्त्यज्ञानं स्यादेव। शुक्त्यज्ञानं यद्यपि अस्माभिर्न ज्ञायते, न दृश्यते, तथापि यस्मात् रजतरूपं कार्यं जातं तस्मात् वयम् अनुमातुं शक्नुमः अत्र शुक्त्यज्ञानमस्ति। तद्वत् केवलस्य सतः जगदाकारेण परिणाम अयोगात् जगद्रूपं कार्यं यस्मात् सद्रूपात् ब्रह्मणः जायते
तस्मादेव सद्रूपे ब्रह्मणि काचित् शक्तिर्वर्तते यया इदं जगत् सृष्टम् इति ज्ञायते। अतः उच्यते कार्यगम्या। वेदादि कार्यलिङ्गगम्या अस्य सद्वस्तुनः शक्तिः। इयं माया ब्रह्मणः शक्तिः इत्युच्यते। शक्तियोगे सति ब्रह्म जगन्निर्माणादौ शक्तं भवति। तथा च जगन्निर्माणादि सामर्थ्यं ब्रह्मणि घटयति निर्विशेषे। तथैव जगत्कारणत्वादि धर्मरहिते केवले ब्रह्मणि जगत्कारणत्वादिकं सर्वं घटयति इयं माया। अतः ब्रह्मणः शक्तिः। वेदादि कार्यजनन सामर्थ्यं मायेत्युच्यते। वस्तुस्वरूप अतिरिक्त सद्भावे दृष्टान्तमाह अग्निशक्तिवदिति। निस्तत्वा कार्यगम्या अस्य परमात्मनः शक्तिः इयमेव माया। अत्र दृष्टान्तः एवं काचित् शक्तिर्भवति इत्यत्र दृष्टान्तः अग्निशक्तिवत्। अग्नौ दाहकत्वशक्तिर्वर्तते, किन्तु कथं ज्ञायते? किम् अस्माभिः सा शक्तिः दृश्यते वा इति चेत् न दृश्यते, किन्तु यदा अग्निं स्पृशामः तदा दाहो जायते। यदि अग्नौ दाहकत्वशक्तिः न स्यात् तर्हि दाहो न स्यात्। यस्मात् दाहो जायते तस्मात् अस्ति अग्नौ दाहकत्वशक्तिः। तद्वदेव यस्मात् निर्विशेषादपि ब्रह्मणः अयं प्रपञ्चः जायते तस्मात् अस्मिन् ब्रह्मणि सद्रूपे ब्रह्मणि मायाख्या शक्तिर्वर्तते इति ज्ञायते। यथा अग्न्यादि स्वरूपातिरिक्तं स्फोटादि कार्यलिङ्गगम्यं वन्यादिनिष्ठं सामर्थ्यमस्ति तद्वत् अग्नौ अग्निस्वरूपातिरेकेण स्फोटादि कार्यलिङ्गगम्यं। स्फोटः अग्नौ ज्वलति सति यः शब्दः भवति तेनैव वयं शब्देनैव अनुमातुं शक्नुमः। अत्र वह्नौ शक्तिर्वर्तते। शक्तेः कार्यलिङ्गगम्यत्वं व्यतिरेकमुखेन दृढयति न हि शक्तिरिति। उत्तरार्धं भवति न हि शक्तिः क्वचित् कैश्चित् बुध्यते कार्यतः पुरा। कुत्रापि शक्तिः इति यत्र व्यवहारो भवति कुत्रापि कार्यतः पुरा कार्योत्पत्तेः पूर्वं तत्र काचित् शक्तिरस्ति इति न ज्ञायते। यदा कार्यं जायते तदानीमेव कार्येण अस्माभिः अनुमीया सा भवति। कार्यम् उत्पद्यते इत्युक्तौ कार्योत्पत्त्यनुकूला शक्तिः अत्र वर्तते। यथा प्रागुक्तं दाहकत्वशक्तिः वह्नौ वर्तते, एवं तत्र तत्र वस्तुनि तत्तत् शक्तिर्भवति, सा च अस्माभिः कार्येण अनुमीया। कार्योत्पत्तेः पूर्वं तु सा नैव ज्ञायते। न हि शक्तिः क्वचित् कैश्चित् बुध्यते ज्ञायते कार्यतः पुरा। न सद्वस्तु सतः शक्तिः न हि वह्ने स्वशक्तिता। सद्विलक्षणतायां तु किं तत्त्वं शक्तेः किं तत्त्वमुच्यताम्। तर्हि इदानीं तस्याः मायायाः स्वरूपं विचारयामः। सा माया सतः भिन्ना वा अभिन्ना वा इति चेत् यद्यपि अयं प्रसिद्धः सिद्धान्तः वर्तते न भिन्ना नाप्यभिन्ना सन्नाप्यसन्नाप्युभयात्मिकानो भिन्नाप्यभिन्नाप्युभयात्मिकानो साङ्गाप्यनङ्गाप्युभयात्मिकानो महाद्भुता निर्वचनीयरूपा इति विवेकचूडामणौ भगवत्पादैः मायायाः स्वरूपं वर्णितम्। तदेव अत्र युक्त्या स्फुटं साधयति। सतः शक्तिः इयं या माया वर्तते इयं केवलं सद्वस्तु नास्ति। न सद्वस्तु सतः शक्तिः न हि वह्ने स्वशक्तिता। दृष्टान्तः यत्र शक्तिर्वर्तते यत्र क्वापि सा शक्तिः यत्र वर्तते तदेव न भवति, तस्मात् भिन्नैव। यत् शक्तिविशिष्टं वस्तु तस्मात् तत्स्वरूपमेव सा शक्तिर्न भवति, तत्स्वरूपात् स्वाश्रय स्वरूपात् भिन्ना। अतएव वह्नौ अपि दाहकत्वशक्तिरस्ति चेत् सा शक्तिः वह्नेः भिन्ना। वह्नौ वर्तते केवलं न तु वह्निरेव सा।
अनन्तरं सद्विलक्षणतायां तु शक्तेः किं तत्त्वमुच्यताम्। एवं शक्तेः कार्यलिङ्गगम्यत्वम् उपपाद्य निस्तत्त्वरूपताम् उपपादयति न सद्वस्तु यस्मात् सत् न सति तस्मात् निस्तत्त्वा इति प्रारुक्तम्। अयमभिप्रायः सद्वस्तु न शक्तिः किं सती उत असति न तावत् सति तथात्वे सतः अभिन्नत्वेन तच्छक्तित्व अयोगात् इदमिदानीम् उक्तम्। यदि माया शक्तिः सती एव स्यात् सद्रूपा एव स्यात् तर्हि सद्वस्तु स्वरूपं सद्वस्त्वभिन्ना सा सद्वस्तुनः शक्तिः इति वक्तुं न शक्यते। शक्ति शक्तिमतोर्भेदात्। यद्यपि शक्ति शक्तिमतोरभेदः इत्यादिकम् उच्यते किन्तु सिद्धान्तरीत्या शक्तिः अन्या शक्तम् अन्यत्। उक्तार्थे दृष्टान्तमाह न हि वह्ने स्वशक्तिता इति। द्वितीयेऽपि किं नरविषाणतुल्या उत सद्विलक्षणा इति विकल्प्य इति विकल्पाभिप्रायेण पृच्छति। सद्विलक्षणतायाम् इति न सति माया न सति यदि तर्हि इतः किं वक्तव्यं सद्विलक्षणा इति वा वक्तव्यम् अथवा असति इति वा वक्तव्यम्। पूर्वमिदम् उक्तं मया सत् असत् मिथ्या इति पदार्थः त्रेधा विभक्तव्यः। सद्रूपं ब्रह्म असत् शशविषाणम् अथवा नरशृङ्गम् इत्युच्यते शून्यं। मिथ्या इत्युक्तौ न सत् न वा असत् किन्तु सत्त्वेन असत्त्वेन वा निर्वक्तुम् अशक्यम् अनिर्वचनीयम्। एवञ्च माया अपि तथैव अनिर्वचनीया। अतः सद्विलक्षणतायां तु तं सिद्धान्तं ज्ञापयितुं साधयितुम् एवं विकल्पं करोति। शक्तेः किं तत्त्वमुच्यताम् शक्तेः सद्भिन्नत्वे सति तत्त्वं किं स्यात् इति विचारणीयम्। तवाद्यं तत्र आद्यं पक्षमनूद्य दूषयति शून्यत्वमिति। शून्यत्वमिति चेत् सद्भिन्ना इति माया तर्हि तत् सद्रूपात् भिन्नं चेत् असद् भवति। असदेव शून्यम् इत्युच्यते। तर्हि माया शून्यम् इति स्यात् इति चेत् न। शून्यत्वमिति चेत् शून्यं मायाकार्यमितीरितं न शून्यं नापि सद्यादृक् तादृक् तत्त्वमिहेष्यताम्। शून्यस्य नामरूपे च तथा चेत् जीव्यतां चिरम् इत्यत्र इत्यर्थः। अर्थात् पूर्वम् एतदुक्तं शून्यस्यापि नामरूपे यदि स्तः इत्युच्यते तर्हि नामरूपविशिष्टं तत् अस्माभिः यद् मिथ्या इत्युच्यते तत्रैव पर्यवस्यति। यतः सद्भिन्नं स्यात् किन्तु प्रतीतिविषयः स्यात् तदेव मिथ्या इत्युच्यते। एवञ्च प्रपञ्चः तादृशः मायापि तादृशी इति अस्माभिरुच्यते। तत्र नामरूपवैशिष्ट्यं सर्वत्र मिथ्यापदार्थेषु वर्तते। मायायामपि तथैव। अत एव क्वचित् केवलं नामरूपशब्देनापि माया उच्यते। यदि भवता शून्यमित्युक्त्वा पुनः तत्रापि नामरूपवैशिष्ट्यम् उच्यते तर्हि मिथ्या इत्येव पर्यवसन्नं। तर्हि भवान् अस्मत्पक्षे आगतः आयुष्मान् भवान् चिरं तिष्ठतु इति प्रागेव उक्तम्। तस्मात् इदानीं किं वक्तव्यं द्वितीयः पक्षः परिशिष्यते इत्याह न शून्यमिति। न शून्यं नापि सद्यादृक् इति उक्तं। माया अनिर्वचनीयं मिथ्या इत्यस्य सर्वस्यापि अयमेव अर्थः। यत् शून्यं न भवति असत् न भवति न सत् सदपि न भवति तर्हि उभयं भवति वा इति चेत् उभयमपि भवितुं नार्हति। परस्परं विरोधात् सत्त्वासत्त्वयोः परस्परं विरोधात् उभयमपि एकत्र न भवति। तर्हि न सत् न असत् न सदसत् किन्तु अनिर्वचनीयं तदेव इह तत्त्वमिष्यताम्। इदमेव मायायाः तत्त्वम्। अर्थात् यथा वेदान्तसारे उक्तम् अज्ञानं तु सदसद्भ्याम् अनिर्वचनीयं तादृक् इदमपि भवति। मायापि तथैव। माया अज्ञानमयोः भेदो नास्ति। एतावानेव भेदः ग्रन्थस्य आदौ उक्तः। सत्त्वशुद्धिविशुद्धिभ्यां
माया विद्येच्छति मते। अनन्तरम् अग्रिमः श्लोकः। अस्मिन् अर्थे श्रुतिं प्रमाणयति नासदासीदिति। नासदासी सूक्तम् इत्युच्यते ऋग्वेदे एकं सूक्तं वर्तते। नासदासीन्नो सदासीत् तदानीं नासीद्रजो नो व्योमा परो यत् इत्यादि तत्र मन्त्राः सन्ति। तं मन्त्रार्थम् अत्र श्लोकरूपेण ग्रन्थकारः सङ्गृह्णाति। नासदासीन्नो सदासीत् तदानीं किं त्वभूत्तमः। तदानीं नाम सृष्टेः पूर्वं न सदासीत् न मायायाः स्वरूपमिदं। माया न सद्रूपा न वा असद्रूपा। किं त्वभूत्तमः। तमः इत्युक्तौ माया, किन्तु तमः आसीत्। तस्य अर्थं वर्णयति। तम आसीत्, तममागूढमित्यादि तमसागूढमित्यादि श्रुतिः प्रमाणम् इत्यर्थः। तत्र नासदासीन् नो सदासीत् तदानीं नासीद्व्योमा नासीद्रजो नो व्योमा परो यत् किमावरीवः कुहकस्य शर्मन् अम्बः किमासीत् गहनं गभीरम् तम आसीत् तम गूढमग्रे प्रकीतम् इति तत्र अग्रे वर्तते। अतः तम् अर्थं सङ्गृह्णाति। किं त्वभूत्तमः व्याख्याने। तर्हि तम आसीदिति कथं सत्त्वमुच्यते इत्यत्र आह। इदानीम् अपरः प्रश्नः। पूर्वमपि एवं प्रश्नः आसीत्। सत् आसीत् इति वक्तुं न शक्यते, कथञ्चित् वक्तुं शक्यते इति सिद्धान्तिना उक्तम्। असदासीत् इति तु वक्तुमेव न शक्यते इत्यपि उक्तम्। तर्हि तमः आसीत् अथवा माया आसीत् इति वक्तुं शक्यते वा इति चेत्, यदि माया आसीत् इत्युच्यते, मायायाः सत्त्वयोगः उच्यते, तर्हि सा माया सती स्यात्। तर्हि सद्भिन्ना सद्विलक्षणा इति प्रागुक्तं विरुध्येत इति चेत् तदा उच्यते स्वतः सत्त्वं नास्ति, स्वतः माया निस्तत्वा, किन्तु ब्रह्मणः या सत्ता सैव सत्ता मायायाः। यतः ब्रह्मण्येव इयं माया वर्तते, ब्रह्म आश्रित्य स्थिता। अतः सद्योगात् तमसः सत्त्वं न स्वतस्तन्निषेधनात्। सद्योगात् ब्रह्मणि या सत्ता वर्तते तद्योगात् तत्सम्बन्धात् मायायामपि सत्त्वं व्यवह्रियते, न तु स्वतः एव मायायां सत्त्वं वर्तते। अत एव द्वितीयत्वं शून्यवन्न हि गण्यते। न लोके चैत्रतच्छक्त्योः जीवितं गम्यते पृथक्। फलितमाह अत एवेति। यतः स्वतः सत्त्वं मायायाः नास्ति, अत एव शून्यस्य इव मायाया अपि द्वितीयत्वं न हि गण्यते, नैवाद्रियत इत्यर्थः। तत्र एवं शङ्का। एतावता किं कृतं, सृष्टेः पूर्वं माया आसीत् इति उक्तं। सद्रूपा नास्ति, तथापि माया आसीत् इति वक्तुं शक्यते इत्यपि उक्तं। तर्हि एकमेवाद्वितीयम् इत्युच्यते। एकमेवाद्वितीयं ब्रह्म, सृष्टेः पूर्वं ब्रह्म व्यतिरिक्तं किमपि नासीत् इत्युच्यते। पुनः माया आसीत् इत्यपि उच्यते। तर्हि इदानीम् अद्वैतभङ्गः। अतः मायापि अस्ति, न केवलं ब्रह्म इति शङ्का स्यात्। तदा उच्यते तथा न। माया ब्रह्मण्येव स्थिता, ब्रह्मणः शक्तिर्माया, शक्तिरूपत्वादेव ब्रह्म भिन्नत्वं तस्याः नास्ति। अभिन्नत्वमपि नास्ति तदन्यत्, किन्तु ब्रह्मणः भिन्नापि इयं माया न। तर्हि द्वैतस्य प्रसक्तिः अथवा अद्वैतभङ्गः कदा भवति स्म इति चेत्, यदि मायायाः स्वत एव सत्त्वमस्माभिरुच्येत यथा ब्रह्मणः, तदा अद्वैतभङ्गः स्यात्। स्वतः सत्त्वं तु अस्माभिर्नोच्यते। एवञ्च स्वतः सत्त्वाभावात् विद्यमानापि माया ब्रह्मणि द्वैतं न प्रसञ्जयति। अत एव द्वितीयत्वं शून्यवत्। यथा शून्यम् इति व्यवहारमात्रेण
तत्र द्वितीयं वस्तु किमपि न भवति, यतः तत् शून्यं। चैत्रः असत् इत्युक्तौ नाम पदद्वयं प्रयुज्यते, पदार्थद्वयमस्ति चेत् तदानीं चैत्रः इति एकः पदार्थः, असदिति अन्यः पदार्थः इति न। यतः असत्वादेव तद्वितीयत्वं नापादयति। तद्वदेव माया अपि स्वतः सत्ता रहिता ब्रह्मणि द्वैतं नापादयति। न हि न लोके चैत्रतच्छक्त्योः जीवितं गम्यते पृथक्, अतएव लोकेऽपि चैत्रः शक्तिमान् इति इत्यताम्। यया कयाचिद् विधया तस्मिन् चैत्रे शक्तिर्वर्तते चेत् तदानीं चैत्रः वर्तते, चैत्रस्य शक्तिरस्ति इति द्वेधा व्यवहारो न भवति। चैत्रापेक्षया चैत्रस्य शक्तिः न पृथक् गण्यते। उदाहरणार्थं चैत्रः वर्तते, मैत्रः वर्तते, चैत्रः शक्तिमान्, एवं सत्यपि चैत्रमैत्रौ स्तः इत्येव व्यवहारो भवति। चैत्रः अस्ति, चैत्रस्य शक्तिरस्ति, मैत्रः अस्ति इति गणना न भवति। अतः शक्तिः क्वापि शक्तापेक्षया पृथक् न गण्यते। अमृतस्य द्वितीयत्व अनङ्गीकारे दृष्टान्तमाह। अमृतस्य इति यत्र लिखितमिव भाति, अतः स्फुटं नास्ति अक्षरम्। अभिप्रायः अयं वर्तते, न लोके लोके चैत्रतच्छक्त्योः जीवितं पृथक् न गम्यते। ननु शक्त्याधिक्ये जीविताधिका दृश्यते, अतः शक्तेरपि पृथक् जीवितत्वम् अस्ति इति शङ्कते। एवं शङ्का शक्तेः पृथक् सत्त्वं वक्तव्यम्। यतः शक्त्याधिक्ये जीवितं चेत् कः जीवति? देवदत्तः जीवति इति स्वीकारे। देवदत्तः जीवति इत्युक्तौ तत्र देवदत्ते जीवनार्थम् अपेक्षिता शक्तिर्वर्तते। एवञ्च शक्तिरस्ति अतः जीवति, यस्य तथा शक्तिर्नास्ति सः म्रियते इति शक्तेरपि पृथक् गणना कर्तव्या भवति। दण्डसत्त्वे घटसत्त्वम् इति रीत्या दण्डाभावे घटाभावः, शक्तेः सत्त्वे जीवितं, शक्त्यभावे मरणम् इति पृथक् गणना कर्तव्या खलु इति चेत् एवं शङ्कायां शक्त्याधिक्ये जीविताधिका दृश्यते, अतः शक्तेरपि पृथक् जीवितत्वम् अस्ति इति शङ्कते शक्त्याधिक्य इति। न शक्तिर्जीवितवर्धने कारणम्, अपि तु ततः तत् कार्यं युद्धकृष्यादीनि इति परिहरति, तत्र वृद्धिकृतीति। तदा उच्यते शक्तिः वर्तते चेत् शक्तिरेव जीवितं प्रति न कारणं। यतः शक्तिमान् यदा कार्यं करोति तदा तत् कार्यम् अस्य जीवनस्य हेतुर्भवति। उदाहरणार्थम् एवं चिन्त्यतां, कश्चन पुरुषः शक्तिमान् वर्तते, सः तण्डुलशाकादिकं सर्वं सङ्गृह्णातुं शक्नोति, पाकं कर्तुं शक्नोति, बहुविधं कर्म कर्तुं शक्नोति, सः शक्तिर्वर्तते। तथापि यदि सः कार्यं न करोति, शक्तिमान् पुरुषः कार्यं यदा न करोति तदा जीवितस्य वर्धनं कथम्? केवलं शक्तिमात्रेण किमपि फलं न सिद्ध्यति। शक्तिमतः यत् कार्यं, शक्तिमान् यत् कार्यं करोति तेन सह जीवति। यथा लोके युद्धकृष्यादिकं, एवञ्च युद्धं कर्तुं समर्थः, कृषिकार्यं कर्तुं समर्थः, एवम् अन्येषु कर्मसु सः समर्थः, सामर्थ्यमस्ति। तस्मात् तत् कार्यम् अस्य जीवितस्य आधिक्ये कारणं, न तु केवला शक्तिः। दाष्टान्तिके योजयति तथा सर्वथेति। सर्वथा शक्तिमात्रस्य मूले एतावत् जातं, शक्त्याधिक्ये जीवितं चेत् वर्धते, तत्र वृद्धिकृत् न शक्तिः,
किन्तु तत् कार्यं युद्धकृष्यादिकं तथा वृद्धिकृत् वृद्धेः कर्ता कः इति चेत् न शक्तिः किन्तु शक्तिकार्यं युद्धकृष्यादिकम् इति पूर्वमुक्तं। पुनर्निगमयति तदेव सर्वथा शक्तिमात्रस्य न पृथक् गणना क्वचित् शक्तिमात्रं केवलं कुत्रापि पृथक् न गण्यते। वह्निरस्ति वह्नौ दाहकत्वशक्तिरस्ति इति पृथक् पृथक् गणना न क्रियते। नास्ति इत्यभिप्रायो न, अस्ति चेदपि सा शक्तिः स्वाश्रयम् आश्रित्यैव तिष्ठति, अतः न पृथक् गण्यते। एवञ्च सर्वथा शक्तिमात्रस्य न पृथक् गणना क्वचित् व्याख्याने पूर्वस्य श्लोकस्य मा भूत् शक्त्याः सद्वितीयत्वं सतः अपि तु तत् कार्यं तत् कार्याणि तत् कार्यं तु तद्भवत्येव इत्याशङ्क्य तस्य तदानीम् असत्वात् तेनापि न सद्वितीयत्वमित्याह शक्तिकार्यमिति। एतावता किमागतम्? मायायाः सद्भावमात्रेण ब्रह्मणः अद्वैतभङ्गो नास्ति, पृथग्गणना नास्ति इति प्रागुक्तम्। अस्तु, माया अथवा शक्तिः केवलं सा स्वयमेव अद्वैतभङ्गे हेतुः न भवति चेदपि माया कार्यं तथा कर्तुं शक्यते। अर्थात् ब्रह्मणि माया कार्यस्य सत्त्वात् तत् कार्यम् अन्यत् ब्रह्म अन्यत् इति द्वैतं प्रसज्यते खलु। इति चेत् एकमेवाद्वितीयमिति आदितः आरभ्य या श्रुतिः अस्माभिरुदाहृता सा कस्याम् अवस्थायाम् उच्यते? सृष्टेः प्राक्। सृष्टेः प्राग् इति कारणेन तत्र कार्यस्य सृष्टिः न जाता। तथा च माया वर्तते चेदपि तस्य पृथग्गणना नास्ति। माया कार्यं तु नैव सृष्टं, तर्हि किम् अवशिष्टं? केवलं ब्रह्मैव। अतः द्वितीयं शङ्क्यते कथम् इति पृष्टम्। द्वितीयं शङ्कितुमपि न शक्यते। अग्रे न कृष्णब्रह्मवृत्तिः सा शक्तिः किन्त्वेकदेशभाक् घटशक्तिर्यथा भूमौ स्निग्धमृद्येव वर्तते। ननु सच्छक्तिः सति ब्रह्मणि सर्वत्र वर्तते उत एकदेशे? एवं प्रश्नः। एतावता ब्रह्मणि मायाख्या शक्तिरस्ति इत्युक्तं कुत्र अस्ति? सर्वात्मना सति वर्तते वा उत क्वचित् देशे वर्तते वा? अतएव खलु व्याकरणे उच्यते तत्र अधिकरणं त्रिविधम् इत्युक्त्वा औपश्लेषिकं वैषयिकम् एवं औपश्लेषिकं वैशेषिकम् अभिव्यापकम्। तत्र तिलेषु तैलम् इत्यस्य अन्यो अर्थः, कटे आस्ते इत्यस्य अन्यो अर्थः। कटे आस्ते इत्यस्य को अर्थः? क्वचिदेकदेशे वर्तते। तिलेषु तैलम् इत्युक्तौ तिलेषु सर्वात्मना तिलान् अभिव्याप्य तैलं तिष्ठति। तद्वत् इह ब्रह्मणि माया अस्ति इत्युक्तौ किं सर्वात्मना ब्रह्म व्याप्य तिष्ठति वा माया उत एकदेशे वर्तते वा इति शङ्कायां नाद्यः मुक्तौ प्राप्य ब्रह्म अभाव प्रसंगात् तदा वदति उभयतापि आपाततः दोषम् आपादयति। मुक्तौ यदि सर्वात्मना ब्रह्म आवृत्य वर्तते माया, तर्हि किं ब्रह्म प्राप्तव्यं तत्र अस्ति? यतः सर्वमपि ब्रह्म मायया आवृतम्, अनावृतं केवलं ब्रह्मैव नास्ति। तर्हि मुक्तः किं प्राप्नोति? द्वितीये तर्हि क्वचित् न सर्वात्मना न वर्तते, क्वचित् एकदेशे वर्तते इति यद्युच्यते, तर्हि परिहारो वक्ष्यते इत्यभिप्रायेणाह न कृष्णब्रह्मवृत्तिः। तदानीं द्वितीयपक्षः एव स्वीक्रियते। सर्वात्मना ब्रह्म व्याप्य तिष्ठति इति न एकदेशे वर्तते, न कृष्णब्रह्मवृत्तिः, न सर्वब्रह्मवृत्तिः माया, किन्तु एकदेशभाक् क्वचिदेकदेशे अस्ति। तत् दृष्टान्तः। शक्तेः अयमेव स्वभावः। शक्तिः क्वचिदस्ति इत्युक्तौ
सर्वात्मना व्याप्य वर्तते इत्यर्थो न एकदेशे वर्तते इत्येव। यथा मृदः घटो जायते इत्युच्यते, तर्हि मृदि अथवा भूमौ घटोत्पत्त्यनुकूला शक्तिरस्ति। कुत्र अस्ति? न सर्वस्यां मृदि अस्ति, किन्तु स्निग्धा मृत् स्नेहगुणः यत्र वर्तते घटनिर्माणार्थं तादृशी मृत्तिका एव अपेक्षिता। सर्वा अपि मृत् घटं वा अन्यं वा विकारं कञ्चित् निर्मातुं न शक्नोति। तद्वत् यथा घटशक्तिः क्वचिदेकदेशे स्निग्धमृदि वर्तते, एवं मायाशक्तिरपि ब्रह्मणः एकदेशे वर्तते। शक्तेः एकदेश वृत्तित्वे प्रमाणमाह पादोऽस्येति अस्मिन् अर्थे श्रुतिरपि वर्तते। एकदेशे वर्तते माया, तस्मात् माया ब्रह्म अनयोर्भेदः। क्वचित् माया वर्तते चेदपि सर्वात्मना माया नास्ति ब्रह्मणि। अतः मायया अनावृतं ब्रह्म अस्त्येव। का श्रुतिः इति चेत् पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। तत्र तावानस्य महिमा ततोऽध्यायांश्च पुरुषः पादोस्य सर्वा भूतानि त्रिपादस्यामृतं दिवि इति श्रुतिः। पादोस्य विश्वा भूतानि इति उपनिषदि वर्तते, पूर्णसूक्ते तु पादोस्य सर्वा भूतानि इति वर्तते। अर्थः समानः। कः अर्थः भवति तस्य इति चेत् तत्र व्याख्याने अधिकं न दत्तम्, अर्थः स्फुटो वर्तते। अस्य ब्रह्मणः सर्वभूतानि सर्वाणि इत्यर्थः सर्वाणि भूतानि एकः पादः, चतुष्पाद ब्रह्म। तत्र पादचतुष्टयमध्ये यदिदं जगदस्माभिर्दृश्यते भूतभौतिकरूपं जगत्, एतत् सर्वं मिलित्वापि केवलं ब्रह्मणः एकः अंशः एकः पादः भवति। तर्हि अन्यत् पादत्रयं कथं कुत्र अस्ति इति चेत् त्रिपादस्ति स्वयं प्रभः इत्युक्तं। स्वप्रकाशरूप त्रिपादस्यामृतं दिवि इति वर्तते। दिवि इति शब्दस्यापि स्वप्रकाशमित्येव अर्थः। एवञ्च मायया आवृतस्य एकदेशस्य सत्त्वेपि एकस्य अंशस्य अथवा एकस्य पादस्य अनावृतं स्वप्रकाशं केवलं ब्रह्म पादत्रयरूपं पृथक् अस्ति इत्येकदेशवृत्तित्वं मायाया वदति श्रुतिः। एवं श्रुतिः मायायाः एकदेशवृत्तित्वं वदति। अर्थात् एवं वदन्त्याः श्रुतेः कोऽभिप्रायः इति चेत् सर्वमपि जगत् ब्रह्म सृजति चेदपि तावता जगदाकारेण ब्रह्मणः परिणामो जातः ब्रह्म इति पृथक् नास्ति इति न मन्तव्यम्। तत्तु पृथगेव वर्तते। कार्यवर्गः यावान् वा भवतु, तस्मात् सर्वस्मादपि स्वप्रकाशं ब्रह्म अन्यदेव इति विवक्षया अयं मन्त्रः प्रवृत्तः। विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् इति कृष्णोऽर्जुनायाः जगतस्त्वेकदेशताम् समानः अर्थः गीतायामपि। विष्टभ्याहमिदं कृत्स्नम् एकांशेन अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् इति पूर्णः श्लोकः। तत्र अपेक्षितम् एव स्वीकृत्य अस्मिन् श्लोके योजयति। विष्टभ्याहम् इदं कृत्स्नं जगत् विष्टभ्य प्रविश्य आवृत्य इति यावत्। एकांशेन कथम् अहं समग्रम् इदं व्याप्नोमि जगत् इति चेत् एकांशेन व्याप्नोमि इति प्रागुक्तश्रुत्यर्थे स्मृतिरपि वर्तते। इति कृष्णोऽर्जुनायाः इति कृष्णः अर्जुनाय आह। तस्य अर्थः जगतस्त्वेकदेशताम्, जगत् ब्रह्मणः एकदेशः इत्यर्थः तत्रापि वर्तते।
अनन्तरं सभूमिं सर्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलं विकारावर्ति चात्रास्ति श्रुतिसूत्रकृतोर्वचः। इदानीं निर्माय स्वरूप सद्भावे प्रमाणमाह सभूमिमिति। पुनः अस्मिन्नेव अर्थे श्रुत्यन्तरं यत् निर्माय स्वरूपं ब्रह्मणः अर्थात् मायासहितं ब्रह्म माया ब्रह्मणः शक्तिः इत्युक्तौ मायारहितं केवलं ब्रह्म नास्ति इति शङ्का मा भूत्। मायारहितं केवलं स्वरूपं वर्तत एव। तदेव निर्माय निर्गता माया यस्मात् तत् निर्मायं तत् स्वरूपं श्रुतिर्दर्शयति। स भूमिं सर्वतो वृत्वा विश्वतो वृत्वा इति वर्तते समानः अर्थः। सः परमात्मा इमां भूमिं सर्वात्मना व्याप्य अत्यतिष्ठद्दशाङ्गुलं केवलं दशाङ्गुल परिमित देशमात्रेण इदं व्याप्नोति इत्युक्तौ अस्मद्रीत्या अयं प्रपञ्चः महान् वर्तते, किन्तु ब्रह्मणः अत्यन्तम् अल्पः देशः अयं भवति। एवं विकारावर्तित तथा हि स्थितिमाह इति सूत्रकारः अत्र चतुर्थाध्याये ब्रह्मसूत्रे इदं सूत्रं वर्तते। विकारावर्ति च तथा हि स्थितिमाह। तथा हि स्थितिमाह इति प्रागुक्तश्रुतिरेव तत्र प्रमाणतया प्रदर्शिता। अर्थः कः इत्युक्तौ विकार अवर्ति। विकारः एव ब्रह्मणः रूपम् इति मा चिन्त्यताम्। विकारेषु यन्न विद्यते प्रपञ्चरूपे कार्येऽपि यन्न विद्यते तथा कार्य संस्पृष्टं केवलं स्वप्रकाशं स्वरूपम् अन्यदस्ति इति सूत्रकारोऽपि ब्रह्मणः निर्माय स्वरूपं दर्शयति। तर्हि निरंशत्वविरोधः इत्यस्य कः परिहारः इत्याशङ्क्य वास्तवनिरंशत्वाभ्युपगमात् न विरोधः इत्यभिप्रायेण श्रुत्यभिप्रायमाह निरंशेऽप्यंशमिति। इदानीम् एकः प्रश्नः। पूर्वम् अपि ग्रन्थेऽपि अयं विचारः आगतः। निरंशं निरवयवं ब्रह्म इत्युक्तम्। अत्रैव स्वगतः भेदो नास्ति इत्यपि उक्तम्। तत्र निरंशं ब्रह्म निरवयवं ब्रह्म इत्युच्यते। अत्र पुनः एकस्मिन् देशे प्रपञ्चः इत्यपि उच्यते। सांशे खलु एकस्मिन् देशे वर्तते इत्यादि व्यवहारः। निरंशे ब्रह्मणि एकस्मिन् देशे प्रपञ्चः अथवा माया इति कथनं कथम् इति चेत् तदा उच्यते वास्तवनिरंशत्वाभ्युपगमात्। वस्तुतः ब्रह्म निरंशमिव निरवयवमिव। तर्हि किमर्थम् अवयवः उच्यते? एकस्मिन् अंशे प्रपञ्चः अस्ति इति चेत् बोधनार्थं तथा उच्यते। किं बोधनीयं वर्तते अत्र? मायाशक्तियुक्तस्यापि प्रपञ्चकारणस्यापि ब्रह्मणः एतत् मायापरिणामरहितस्वरूपम् अन्यदस्ति इति बोधयितुम् एवम् अंशं कल्पयित्वा श्रुतिर्वदति। निरंशेऽपि अंशमारोप्य कृत्स्नेंशे वेति पृच्छता। यतः विकल्पः तथा कृतः। ब्रह्मणि मायाशक्तिरस्ति चेत् किं सर्वत्र वर्तते उत एकस्मिन् देशे इति विकल्पः कृतः खलु। अतः वस्तुतः अयं प्रश्नः अनुपपन्नः निरंशत्वात्। तथापि प्रश्नस्य समाधानार्थम् अंशं कल्पयित्वा समाधानम् उच्यते। तद्भाषयोत्तरं ब्रूते। यथा प्रश्नः तथा उत्तरम्। श्रुतिश्रोतृहितैषिणी। अतः श्रुतिः श्रोतृहितैषिणी। श्रोता प्रतिपाद्यम् अर्थं कथञ्चित् जानीयात्, यया कयाचित् विधया जानीयात्। अतः श्रोतुः बोधनम् अनायासेन भवतु इति धिया श्रुतिः निरंशेऽपि अंशमादाय अंशं कल्पयित्वा वदति। सत्तत्त्वमाश्रिता शक्तिः कल्पयेत् सति विक्रियाः।
वर्णा भित्तिगता भित्तौ चित्रं नानाविधं यथा। एतावता किं कृतम् इति चेत् ब्रह्मणि माया वर्तते, मायाशक्तियुक्तं ब्रह्म जगत् सृजति इत्युक्तम्। एवञ्च यदर्थं ब्रह्मणि माया समर्थिता तदिदानीम् आह। ब्रह्मणः निर्विशेषत्वेपि निर्गुणत्वेपि मायावशादेव इदं सर्वं भवति। एवञ्च मायाशबलितं ब्रह्म जगत्कारणम् इति एतावता स्थितम्। तर्हि कथम् इयं माया जगत् सृजति? ब्रह्मणि स्थिता तस्य शक्तिभूता इयं माया कथं सृजति? दृष्टान्तः। सत्तत्त्वमाश्रिता शक्तिः, सत्तत्त्वं ब्रह्म आश्रित्य सा माया शक्तिः सती विक्रियाः कल्पयेत्। सती ब्रह्मणि विक्रियाः विकारान् कल्पयेत् इति जनयेत्। स्वयं तत्र स्थित्वा माया ब्रह्मणि स्थित्वा बहुविधान् विकारान् सृजति। स्वस्य सत्ताराहित्यात् किञ्चित् स्थानम् अपेक्षितं, तदेव स्थानं ब्रह्म। एवञ्च तत्र स्थित्वा किं करोति इयं माया? बहुविधान् विकारान् सृजति। दृष्टान्तः। वर्णा भित्तिगता भित्तौ चित्रं नानाविधं यथा। यथा वर्णाः चित्रं रचयन्ति, किन्तु वर्णानां स्थानार्थं कश्चन आश्रयः अपेक्षितः। अतः चित्रकारोऽपि यदा चित्रं रचयति तत्र वर्णाः अपेक्षिताः, किन्तु वर्णानां कश्चन आश्रयोऽपि अपेक्षितः। तदानीं वर्णाः चित्रस्य कारणानि भवन्ति। कथं कारणानि भवन्ति? स्वयं भित्तिम् आश्रित्य, स्वयं वर्णाः भित्तिम् आश्रित्य नानाविधं चित्रं रचयन्ति यथा, तद्वदेव माया स्वयं ब्रह्म आश्रित्य तत्र नानाविधं विकारं सृजति। आद्यो विकार आकाशः सोऽवकाशस्वरूपवान् सोऽवकाशस्वभाववान् आकाशोऽस्तीति सत्तत्वम् आकाशे विनुगच्छति। इतः परं सृष्टिः क्रमेण उच्यते। आत्मना आकाशः सम्भूतः, आकाशाद् वायुः, वायुरग्निः, अग्निरापः, अद्भ्यः पृथिवी इति पञ्चभूतानाम् उत्पत्तिक्रमः। अयमेव क्रमः सर्वत्र सिद्धान्ते आश्रियते, श्रुतः अयं क्रमः। अतः तत्र श्रुतौ प्रथमं कार्यम् आकाशम् इति श्रावितम्। तस्मात् आद्यो विकार आकाशः। तस्य किं लक्षणम् इति वदति? सोऽवकाशस्वभाववान्। आकाशस्य किं लक्षणं? शब्दगुणकम् आकाशम्। सिद्धान्ते एवं वक्तुं न शक्यते। कुतः? आकाशे एव शब्दः वर्तते इति न। शब्दस्तु सर्वेष्वपि पञ्चस्वपि भूतेषु वर्तते। तस्मात् शब्दगुणकम् आकाशम् इति आकाशस्य लक्षणं न भवति। अवकाशस्वभाववान्। इदमेव अन्यत्र मूर्तद्रव्याणाम् अवकाशप्रदातृत्वम् इत्युच्यते। स्पेस् इति आङ्ग्लभाषायां वदामः, तदेव अवकाशः। अवकाशस्वभाववान् आकाशः। आकाशेऽस्तीति सत्तत्वम् आकाशे विनुगच्छति। सद्रूपात् ब्रह्मणः अयम् आकाशः सृज्यते। तस्मात् कारणे विद्यमानः सः सत्तारूपः गुणः कार्ये प्यायाति। ब्रह्मा कारणं, ब्रह्मणि सत्ता वर्तते, ब्रह्मणः कार्यम् आकाशः इति कारणेन ब्रह्मणि विद्यमाना सत्ता आकाशे प्यायाति। तेन सन् आकाशः, यथा लोके सन् घटः इति भवति, तद्वदेव आकाशः सन् इति व्यवहारः। सत्त्वं ब्रह्मणः आगतम्। अस्तु, इतोपि पञ्चभूतानां गुणाः कथं क्रमेण वर्धन्ते इत्यादि विषयाः सन्ति। श्वः पश्यामः। प्रश्नाः सन्ति वा? महोदय, श्वः एव अस्माकम् अन्तिमवर्गः। श्वः एव अन्तिमदिवसः इति। अस्तु। एवं खलु? तत् पश्यामः कथं कर्तव्यमिति। यतः इतोपि महान् भागः अवशिष्टः वर्तते, एकस्मिन् दिने समापयितुं न शक्यते।
अत्र एते शन्तनुमहोदयाः सन्ति वा? न, अत्र नास्ति, अधुना नास्ति। भवान् अपि कर्तुं शक्नोति, शन्तनुमहोदयान् सूचयतु। अस्तु महोदय। एकवारं वयं दूरवाणीद्वारा वार्तालापं कृत्वा कथमिति चिन्तयामि। अस्तु महोदय। अस्तु। नमः श्री शङ्करानन्द गुरुपादाम्बुजन्मने सविलास महामोह ग्रासैककर्मणे। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्ता सा